Sarvebhyo Namaskaraha. Welcome back to my channel. Since 8th verse, we have been learning about the unique virtues of Lord Sri Rama. In 15th verse, few more virtues exist. Let's see. सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुरदीनात्मा विचक्षणः. पदच्छेदः. सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः. पदपरिचयः. सर्वशास्त्रार्थतत्त्वज्ञः अकारान्तः पुल्लिङ्गः प्रथमा विभक्तिः एकवचनम्. स्मृतिमान् तकारान्तः पुल्लिङ्गः प्रथमा विभक्तिः एकवचनम्. प्रतिभानवान् तकारान्तः पुल्लिङ्गः प्रथमा विभक्तिः एकवचनम्. सर्वलोकप्रियः अकारान्तः पुल्लिङ्गः प्रथमा विभक्तिः एकवचनम्. साधुः उकारान्तः पुल्लिङ्गः प्रथमा विभक्तिः एकवचनम्. अदीनात्मा नकारान्तः पुल्लिङ्गः प्रथमा विभक्तिः एकवचनम्. विचक्षणः अकारान्तः पुल्लिङ्गः प्रथमा विभक्तिः एकवचनम्. व्याकरणांशाः. साधुः अदीनात्मा साधुरदीनात्मा विसर्गसन्धिः. सर्वलोकप्रियः इदं समस्तं पदम्. सर्वे च ते लोकाः सर्वलोकाः कर्मधारयः. सर्वलोकानां प्रियः सर्वलोकप्रियः षष्ठी तत्पुरुषः. अदीनात्मा न दीनः अदीनः नैतत्पुरुषसमासः. अदीनः आत्मा यस्य सः अदीनात्मा बहुव्रीहिः. विचक्षणः इति कृदन्तं वि इति उपसर्गपूर्वक चक्षुधातोः ल्युट् प्रत्ययः. शास्त्रम् इत्यत्रापि कृत्प्रत्ययः वर्तते. शासधातोः ष्ट्रन् इति प्रत्ययः. स्मृतिमान् इत्यत्र मतुप् इति तद्धितप्रत्ययः. प्रशस्ता स्मृतिः अस्य अस्ति इत्यस्मिन् अर्थे मतुप् प्रत्ययः. अन्वयः. अस्मिन् श्लोकेऽपि किमपि क्रियापदं नास्ति, किन्तु श्लोकस्य सुलभतया अवगमनार्थम् अस्ति इति पदस्य अध्याहारः कर्तव्यः. सः रामः पुनः कीदृशः अस्ति? सः रामः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः च अस्ति. अयं खण्डान्वयः. दण्डान्वयोऽपि एवमेव. स च रामः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः च अस्ति. भावार्थः. अस्मिन् श्लोकेऽपि नारदः श्रीरामस्य गुणविशेषान् अधिकृत्य इतोपि वर्णयति. सः रामः शास्त्राणां मर्मज्ञः दृढस्मृतिः अलौकिकबुद्धिसम्पन्नः सर्वजनप्रियः सज्जनः अदीनस्वभावः तथा विवेकसम्पन्नः वर्तते. Sri knew the real meaning of the scriptures. His memory power was very high. He had a remarkable wit. He was loved by everyone in the world. Also, he was pious and high-minded one. He was clever. That's what this verse says. Let's see what happens in next verse. To continue the journey of learning Sankshepa Ramayana, subscribe to my channel and click the bell icon.